ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां मीमांसकमते लाघवमस्ति इत्ययमंशः मूलानुरोधेन दृष्टः अस्ति। तत्र चत्वारः कार्यकारणभावाः भवन्ति इत्येवमंशः निरूपितः मीमांसकमते, अथवा वक्ष्यमाणरीत्या एकः एव वा इति लाघवम् इत्यंशः प्रदर्शितः। तत्र व्याख्यानमपि अर्धांशे दृष्टमासीत्। प्रथमः कार्यकारणभावः व्याख्यानानुरोधेन दृष्टः आसीत्। तदुत्तरकाले तत्सत्त्वे स्वप्रयोज्य अभावप्रतियोगित्वसंसर्गेण इति पङ्क्तिः अस्ति, तस्याः व्याख्यानम् अग्रे। तत्सत्त्वे नाम नयः सत्त्वे, पूर्वं तावत् नयः असत्त्वे इत्येवम् आरब्धम्। नयः असत्त्वे प्रयोज्यत्वसंसर्गेण आख्यातार्थकृतौ विध्यर्थः अन्वेति इत्यंशः उक्तः आसीत्। इदानीं तत्सत्त्वे नाम नै यदि वाक्ये वर्तते चेत् कथमन्वयः इत्युच्यते। स्वप्रयोज्येति, स्वप्रयोज्य अभावप्रतियोगित्वसंसर्गेण तत्र उच्यते। स्वप्रयोज्येति स्वविषयकज्ञानविशेषजन्य अनुमितिजन्य स्वनिरूपितकारणतावच्छेदकीभूत सम्बन्धनाशकालीन अभावप्रतियोगित्वसंसर्गेणेत्यर्थः। अत्र नकलञ्जं भक्षेदित्यस्मिन् स्थले निवर्तनविधिना बुध्यते, विधिप्रत्ययेन। यतोहि नै वर्तते इति कृत्वा नयः तात्पर्यग्राहकत्वं स्वीकृत्य विधिप्रत्ययस्य निवर्तनायां लक्षणा इत्येवम् अस्ति पक्षः। तस्मात् विधिना निवर्तना बुध्यते। तादृशनिवर्तनाविषयकज्ञानं नाम हेतुज्ञानम्। अत्र अग्रे अनुमितिः उक्ता अस्ति। तादृशनिवर्तनाविषयकज्ञानविशेषजन्य अनुमितिः इत्यस्ति। तस्मात् तत्र स्वविषयकज्ञानविशेषः इत्यनेन निवर्तनाविषयकव्याप्तिज्ञानं हेतुज्ञानं स्वीकार्यम्। हेतुज्ञानं कीदृशं भवति इति चेत् अयम् अस्मान् निवर्तताम् इत्याकारक आप्त इच्छा विषयी, आप्तेच्छा प्रयुक्त अभावप्रतियोगी कृतिविषयत्वम् इत्येवं सामान्यतः भवति। विशेषतः हेतुः तत्र उच्यते अग्रे गत्वैव। सामान्यतः एवं भविष्यति। नकलञ्जं भक्षेदित्यस्मिन् स्थले अयमस्मान् निवर्तताम्, यः पुरुषः, सामान्यतः सर्वे पुरुषाः अत्र विषयीक्रियन्ते। तस्मात् कलञ्जभक्षणात् पुरुषाः निवर्तन्ताम् इत्याकारक इच्छा, इच्छा नाम अत्र निवर्तना इति स्वीक्रियते। वस्तुतः वैदिकस्थले इच्छा इति न भवति, विजातीयव्यापारः, शाब्दभावना। तादृशशाब्दभावना निवर्तना या वर्तते, तादृशनिवर्तना प्रयुक्तः यः अभावः, तादृश अभावप्रतियोगिनी या कृतिरस्ति, तादृशकृतिविषयत्वं कलञ्जभक्षणे अस्ति इत्येवम्। अथवा निवर्तनाविषयीभूत कृतिविषयत्वम् इत्येवमपि वक्तुं शक्यते। निवर्तनाप्रयुक्त अभावप्रतियोगिकृतिविषयत्वम् इत्यादि अपेक्षया निवर्तनाविषयीभूत कृतिविषयत्वं, निवर्तनाविषयीभूता कृतिः कलञ्जभक्षणानुकूला कृतिः, तद्विषयत्वं कलञ्जभक्षणे अस्ति इति कृत्वा तत्र इदं हेतुज्ञानं भवति। तादृशहेतुज्ञानविशेषः इत्यस्ति, नाम व्याप्तिज्ञानं ग्राह्यं। व्याप्तिज्ञानेऽपि हेतुर्विषयः, हेतौ निवर्तनघटकीभूता अस्ति। अतः स्वविषयकज्ञानविशेषः इति निवर्तनघटितहेतुघटितं यद्व्याप्तिज्ञानं, तादृशव्याप्तिज्ञानविशेषः वर्तते। तज्जन्य अनुमितिर्भवति कलञ्जभक्षणं मदनिष्टसाधनम् इत्येवमनुमितिर्भवति। अनिष्टसाधनत्व अनुमितिर्भवति। तादृश अनुमितिजन्यः यः स्वनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशः। अत्र स्वम् इत्यनेन प्रवृत्तिर्ग्राह्य, प्रवृत्तिनिरूपित
कारणतावच्छेदकीभूतः यः सम्बन्धः तादृशसम्बन्धस्य नाशो भवति। यतोहि अनिष्टसाधनत्व अनुमानेन अनिष्टसाधनत्व अनुमित्य किं क्रियते? प्रवृत्त्यभावः सम्पाद्यते। तर्हि प्रवृत्त्यभावः कथं सम्पाद्यते इति चेत् इष्टसाधनताज्ञाने अप्रामाण्य आक्षेपद्वारा सम्पाद्यते। तर्हि तादृशप्रवृत्ति कारणतावच्छेदकीभूतः यः सम्बन्धः नाम स्वरूपसम्बन्धः अत्र वर्तते। स्वरूपसम्बन्धः तादृशस्वरूपसम्बन्धस्य नाशः अनया अनुमित्या क्रियते इत्येवं। कथम् अत्र कारणतावच्छेदकमित्यत्र कारणं किं तर्हि अत्र विवक्षितम् इति चेत् प्रतिबन्धकभावः इति। अनिष्टसाधनत्वज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकमस्ति। तादृश प्रतिबन्धकभावः अनिष्टसाधनत्वज्ञानाभावः यः वर्तते तत् स्वरूपसम्बन्धेन तत्र आत्मनि वर्तते। प्रवृत्तिरपि समवायसम्बन्धेन आत्मन्युत्पद्यते। समवायो वा तादात्मादिसम्बन्धेन आत्मन्युत्पद्यते इत्येवम्। तर्हि कारणतावच्छेदकसम्बन्धः स्वरूपसम्बन्धः। तादृशस्वरूपसम्बन्धस्य नाशः अनुमित्या अनिष्टसाधनत्वानुमित्या क्रियते इत्येवं। किमर्थम्? अनिष्टसाधनत्वज्ञानस्य अभावः अपेक्षते। यदि अनिष्टसाधनत्वज्ञानं भवति, प्रतियोगिज्ञानं भवति, तर्हि प्रतिबन्धक अभावस्य ज्ञानस्य इति न प्रतिबन्धकाभावस्य यः सम्बन्धः तादृशसम्बन्धस्य नाशः प्रतिबन्धकेन कृतो भवति इत्येवम्। नाम अभावस्य यः स्वरूपसम्बन्धः, प्रतिबन्धकाभावः स्वरूपतः कारणं, तस्य यः स्वरूपसम्बन्धः तादृशस्वरूपसम्बन्धः कारणतावच्छेदकसम्बन्धः। प्रतिबन्धकाभावः स्वरूपसम्बन्धेन स्थित्वा कार्यं जनयति इति कारणतावच्छेदकसम्बन्धः स्वरूपसम्बन्धः। तादृशस्वरूपसम्बन्धः कदा विघटितो भवति इति चेत् प्रतिबन्धकम् अस्ति चेत्। प्रतिबन्धकं किम्? अनिष्टसाधनत्वज्ञानम्। अनिष्टसाधनताज्ञानभावः अपेक्षते। अत्र अनिष्टसाधनताज्ञानमेव अस्ति इति प्रतिबन्धकीभूतं यज्ञानं तत् स्व अभावस्य यः स्वरूपसम्बन्धः तं नाशयति, विघटयति इत्येवम्। अतः तादृश अनुमितिजन्यः यः सम्बन्धनाशः। कीदृशः सम्बन्धनाशः इति चेत् स्वनिरूपितकारणतावच्छेदकीभूतस्य सम्बन्धस्य नाशः, सः अनुमितिजन्यो भवति इति। नाम अत्र प्रवृत्तिः। तादृशसम्बन्धनाशकालीनः यः अभावः, कः अभावः इति चेत् प्रवृत्तेरभावः। यतोहि यदा सम्बन्धः नष्टः, प्रतिबन्धकाभावस्य यः सम्बन्धः स्वरूपसम्बन्धः कारणतावच्छेदकीभूतः सम्बन्धः सः यदि नष्टः, तर्हि तत्काले प्रवृत्त्यभावः भवति। कारणतावच्छेदकसम्बन्धो नास्ति, नाम कारणं नास्ति चेत् कार्यमपि न भवति। अतः तादृशसम्बन्धनाशकालीनः यः अभावः, तादृश अभावप्रतियोगित्वम् एव अत्र निवर्तनायाः कृत्या सह सम्बन्धः। अभावः प्रवृत्त्यभावः उक्तः, तत् प्रतियोगित्वं कृतो अस्ति एवं रीत्या। इदमेव अत्र उक्तं। स्वप्रयोज्यः यः अभावः, अत्र स्वं स्वप्रयुक्तः अभावः प्रवृत्त्यभावः। एतावान् सर्वोऽपि अंशः यः अत्र प्रविष्टः अस्ति, अभावः कालीनपर्यन्तं यो यः विषयः अस्ति, सः सर्वोऽप्यंशः प्रयोज्यमित्यनेन अत्र विवक्षितः अस्ति। एवम्। अतः तत्प्रतियोगित्वरूपसंसर्गेण निवर्तन प्रवृत्तौ नाम आख्यातार्थकृतौ अन्वेति इत्येवम्। अतः नै यदि वर्तते विध्यर्थः निवर्तन एतादृशसम्बन्धेन स्वप्रयोज्य अभावप्रतियोगित्वसम्बन्धेन कृतो अन्वेति इत्येवम्।
अस्य सम्बन्धस्य गुरुभूतसम्बन्धस्य सार्थक्यम् अग्रे स्वयं ग्रन्थकारः वक्ष्यति। अयमेवांशः उक्तः निरूपयिष्यते च इदमुपरिष्टात् अग्रे अयमंशः स्पष्टीक्रियते। किमर्थम् अत्र अनुमितिजन्यः यः सम्बन्धनाशः कारणतावच्छेदकीभूतम् इत्यादि सम्बन्धनाशः इति किमर्थमुच्यते, तादृशनाशकालीनत्वम् अभावे किमर्थं विशेषणम् इत्येवं सर्वोऽप्यंशः अग्रे निरूपयिष्यते। ननु भवदुक्तिः कम्बल्यां भुञ्जानस्य लोमगणना अनुकरोति। मम मते 8 तम मते 4 इति किमत्र लाघवम् आह एक एव वा इत्येवम्। एकः एव वा इति लाघवमित्यग्रे वक्ष्यमाणरीत्या एकः एव वा इति लाघवमित्यग्रे पङ्क्तिरस्ति। अस्याः अवतरणिका अस्य पक्षस्य अवतरणिका अत्र उच्यते। अत्र इदानीं मीमांसकेन किं कृतं भवति, नैयायिकानां मते सप्तकार्यकारणभावाः आपादिताः, अन्ततो गत्वा नातिरात्रे षोडशिनं गृह्णाति इति वाक्यानुसारेण 8 कार्यकरणभावाः आपादिताः। मन्मते लाघवमस्ति इति वक्तुं गतः, परन्तु अन्ततो गत्वा पुनः 4 कार्यकरणभावाः तेन अत्र उक्ताः। तर्हि मीमांसकमतेपि गौरवमस्ति एव, अत्यन्तं लाघवमिति किमपि नास्ति। तेषां मते 8 कार्यकरणभावाः, एतेषां मते 4 कारणभावाः। तर्हि अत्र गौरवं मीमांसकस्याप्यस्ति। यदि किञ्चित् तावत् नास्त्येव इत्यादि एकः एव कार्यकरणभावः इत्यादि यदि मीमांसकस्य अस्ति चेत् अत्यन्तं वक्तुं शक्यते तेषाम् अपि आधिक्यमस्ति एव किल इति प्रश्नः भवति। तदर्थमुक्तं कम्बल्यां भुञ्जानस्य लोमगणना कथामनुकरोति। कम्बली वस्त्रविशेषः, तत्र कश्चित् एतत् भोजनं करोति, तत्र लोमगणना क्रियते। अत्र मम एतावल्लब्धं भवतः एतावल्लब्धम् इत्येवं लब्धं किल दोषः सञ्जातः। तत्र कम्बल्यां यदि भोजनं क्रियते, कम्बल्यां विद्यमानानि यानि लोमानि वर्तन्ते, तानि लोमानि तत्र भोजनपात्रे यदि एवं भवति तर्हि सः दोषाय भवति। भोजनकाले तादृशलोमसम्बन्धः तत्र ओदनेन सह सञ्जातः इति दोषस्तु दोषः एव। न मम पत्रे तावत् 8 लोमानि लब्धानि, तस्य पत्रे तावत् 4 लोमानि लब्धानि चेत् लोमानि लब्धानि किल, दोषस्तु दोषः एव। तत्र भोजनकाले लोमसम्बन्धः यदि भवति तर्हि तत् दोषः एव। तर्हि भवतां मते 8, एतेषां मते 4, दोषः दोषः एव एवं यदि उच्यते, अतः अत्र लाघवं किमपि नास्ति इत्येवं यदि चिन्त्यते, मम मते 8, तव मते 4, अस्तु सञ्जातः किल दोषः। तत्र यथा ओदनपात्रे लोम तु वर्तते, 4 वा लोमानि वर्तन्ते, तर्हि दोषस्तु दोषः एव इत्येवं यदि उच्यते, अतः उच्यते किमत्र लाघवम् इति यदि प्रश्नः क्रियते परैः, अतः उच्यते एकः एव वा इत्येवं पक्षः आरब्धः। कः सः कार्यकारणभावः एकः उच्यते, निपातोपसर्गप्रातिपदिकातिरिक्तशब्दगम्यः यः सुपुपात्तलिङ्गसङ्ख्याव्यतिरिक्तः अर्थः तत्प्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्ग अनन्वयि भावनाविशेष्यतासम्बन्धेन आख्यातपदजन्योपस्थितिः कारणम् इत्येकः एव सः इत्येवं एकः एव कार्यकारणभावः अस्मिन् मते वक्तुं शक्यते इति। कार्यकारणभावः कः इत्यंशः दर्शितः। निपातोपसर्गप्रातिपदिकातिरिक्तशब्दगम्यः यः, अत्र सामान्यतः एवं चिन्तयितुं शक्यते, कृतौ सर्वेषां पदार्थानाम् अन्वयः अस्ति। अत्र एक एव कार्यकारणभावः इति अंशः कमंशमादाय इति चेत् एकः एव प्रकारविशेषभावः भवति इति नास्ति। ये अंशाः पूर्वं परिगणिताः के इति चेत् विध्यर्थः, तत्रापि नै समभिव्याहारः अस्ति नास्ति इत्येवं रीत्या विधेः प्रकारत्वं स्वीकृत्य, नयर्थस्य प्रकारत्वं स्वीकृत्य, तत्रापि लिङ्गसमभिव्याहारः अस्ति न वा इत्यादि विचारं कृत्वा, अनन्तरं कृतेः मुख्यप्रकारत्वं स्वीकृत्य नैयायिकानां मते उक्तम्, एतेषां मते प्रथमान्तार्थं प्रकारीकृत्य तत्रापि अस्ति न वा इत्येवं विचारं कृत्वा विचारः कृतः। नाम 3 प्रकाराश्चिन्त्यन्ते तावदेव, विध्यर्थः, नयर्थः, प्रथमार्थः। एतदादायैव प्रथमार्थस्थाने कृतिः आसीत्,
इत्यादाय परेषां मते दूषणं दत्तम् एतदादायैव अस्मन्मते चिन्त्यम् एतदादाय चिन्त्यमाने एकः एव कार्यकारणभावो भवति इत्येवम् एतेषां त्रयाणां प्रकारत्वं मनसि निधाय यदि अस्माभिः विचारः क्रियते एकः एव कार्यकारणभावः वक्तुं शक्यते अनुगमः कर्तुं प्रकारस्य अनुगमः कर्तुं शक्यते यथा परैः अपि द्वितीये कार्यकारणभावे तत्र अनुगमः कृतः अस्ति नै समभिव्याहृत बलवदनिष्ठ अननुबन्धित्व अतिरिक्तलिङ्गर्थः कः सः अतिरिक्तः लिङ्गर्थः इति चेत् इष्टसाधनत्वं कृतिसाध्यत्वम् इति द्वयमस्ति द्वयोः अपि एकयोक्त्या अनुगमः कृतः अस्ति नै समभिव्याहृत बलवदनिष्ठ अननुबन्धित्व अतिरिक्तत्वेन रूपेण लिङ्गार्थत्वं बलवदनिष्ठानुबन्धित्वं त्यक्त्वा अन्यः यः लिङ्गर्थः इत्यनेन इष्टसाधनत्वं कृतिसाध्यत्वम् इत्येतदुभयं स्वीक्रियत्वं शक्यते तर्हि प्रकारद्वयमस्ति एकेनैव कार्यकारणभावेन तत्र प्रकारस्य अनुगमं सम्पाद्य एकेनैव कार्यकारणभावेन प्रकारविशेष्यभावद्वयानुरोधेन यः अंशः तत्र अस्ति तत्सर्वोऽपि सङ्गृहीतमस्ति तद्वदेतैः तत्र उच्यते अस्माभिरप्यनुगमः कर्तुं शक्यते विचार्यमाणानां प्रकाराणाम् अनुगमं कृत्वा इत्येवम् अतः अत्र एतं त्यक्त्वा अन्येपि कार्यकारणभावाः वर्तन्ते नाम अत्र कृतेः उपरि प्रकारीभूयमानाः यावन्तः पदार्थाः वर्तन्ते तेषां सर्वेषाम् अनुगमं सम्पाद्य अयं कार्यकारणभावः अस्ति कृतेः यः प्रकारः तादृशप्रकारस्यापि कश्चित् प्रकारः वर्तते तत्र यः प्रकारविशेष्यभावः अस्ति तत्रापि मीमांसकस्य कार्यकारणभावः वक्तव्यः सः अनेन न सङ्गृहीतो भवति इदं मनसि स्थापनीयम् एकः एव कार्यकारणभावः इत्यत्र सर्वांशे शाब्दबोधे एकः कार्यकारणभावः इति मीमांसकेनापि वक्तुं न शक्यते अपि तु मुख्यविशेष्ये यावन्तः प्रकाराः सम्भवन्ति तान् सर्वानपि प्रकारान् अनुगमय्य एकः कार्यकारणभावः एतैः उच्यमानः अस्ति प्रकारस्य उपरि ये प्रकाराः भासन्ते तत्रत्यः यः प्रकारविशेष्यभावः तत्सम्बन्धी यः सम्बन्धी यः कार्यकारणभावः सः अनेन कार्यकारणभावेन न सङ्गृहीतो भवति तदर्थं च कार्यकारणभावान्तरम् अन्वेषणीयमेव परन्तु कथायां वादे अयं विचारः नानीयते किमर्थं परमतेपि अस्माभिस्तस्मिन् अंशे आपादनं न कृतं परमते यस्मिन् अंशे आपादनं कृतं तस्मिन् अंशे एव अस्मन्मतं स्प्रष्टव्यमस्ति परमते तु विध्यर्थः नयर्थः कृतिरूपः अर्थः इत्येतान् त्रीन् अर्थान् आदाय प्रकारीकृत्य विचारः कृतः तानेव त्रीन् अर्थान् आदाय अस्माकं कथं भवति इत्येव निरूपणम् अतः अयम् अंशः मनसि सर्वदा स्थापनीयः एकः एव इत्यनेन उक्तेषु त्रिषु अर्थेषु एकः एव कार्यकारणभावो भवति न तु शाब्दबोधे एकः एव इति अंशः नास्ति इत्येवम् अस्तु कः सः कार्यकारणभावः प्रकाराणां कथं तत्र अनुगमः क्रियते इत्येवम् अत्र उच्यते अत्र मुख्यविशेष्यभूता अस्ति कृतिः सा च कदाचित् तत्र कृतिः इति पदेनापि बुध्यते कृतिः इति प्रातिपदिकेनापि कृतेर्बोधः भवति आख्यातेनापि कृतेर्बोधः भवति अनन्तरं कृत्प्रत्ययेनापि कृतेर्बोधः भवति अतः भावना इति शब्देनापि कृतेर्बोधः भवति यथा द्रव्यम् इत्यनेन शब्देन घटस्यापि द्रव्यत्वेन रूपेण बोधः इष्यते ताद्वत् तर्हि कृतेः अनेकैः पदैः बोधः सम्भाव्यते कृतिपदेन आख्यातेन अनन्तरं कृत्प्रत्ययेन कृत्यप्रत्ययेन कदाचित् तद्धितेनापि भवति कृतपूर्वी इत्यस्मिन् स्थले तद्धितेनापि कृतेर्बोधः मीमांसकैः स्वीक्रियते अतः तत्र अनेकैः पदैः कृतेर्बोधः अस्ति तत्र केन पदेन बुध्यमाना कृतिर्ग्राह्या इत्यस्मिन् अंशे अत्र उच्यते लिङ्ग अनन्वयी भावना लिङ्ग अनन्वयी भावनाविशेषतासम्बन्धेन अत्र लिङ्ग अनन्वयी इत्यस्य लिङ्गस्य सम्बन्धः यस्याः कृत्या सह न भवति
सा कृतिरत्र ग्राह्या लिङ्ग अनन्वयी लिङ्गस्य सम्बन्धः नास्ति। तर्हि लिङ्गस्य सम्बन्धः को भवति इति चेत् कृति इति प्रातिपदिकेन उपात्ताया कृतिः भावना अस्ति तत्र लिङ्गसम्बन्धः भवति। आख्यातेन उपात्ताया कृतिरस्ति तत्र लिङ्गसम्बन्धः न भवति। किमर्थम्? आख्यातस्य लिङ्गमर्थः इति नास्ति एव। पचति इति स्त्रीलिङ्गशब्दसमभिव्याहारेऽपि भवति, पुल्लिङ्गशब्दसमभिव्याहारेऽपि भवति। रामः पचति, रमा पचति, तत्र व्यत्यासो नास्ति। अतः पचति इत्यत्र लिङ्गं नैव बुध्यते। अतः आख्यातेन बुध्यमानाया कृतिः सा लिङ्ग अनन्वयिनी अस्ति। एवं कृत्यप्रत्ययादिना बुध्यमानापि कृतिः लिङ्ग अनन्वयिनी भवति, परन्तु अत्र तत्र तेषां सर्वेषामपि अनुगमः अस्ति एव। परन्तु अत्र किं वार्यते इति चेत् कृतिः इति प्रातिपदिकं वा भावना इति प्रातिपदिकं वा तादृशप्रातिपदिकेन कृतेः उपस्थितिर्या भवति तस्याः कृतेः विशेष्यत्वम् अत्र वार्यते, मुख्यविशेष्यत्वं वार्यते। नाम इतरेषां प्रति नाम कारकाणां प्रति विशेष्यत्वं वार्यते, मुख्यविशेष्यत्वम् इत्यादि मास्तु। किमर्थं? तत्र कृत्यप्रत्ययेन उपात्तायाः भावनायाः मुख्यविशेष्यत्वं नास्ति, अपितु कारकाणाम् अन्वयिनी कृतिः कीदृशी इत्येवमत्र विचारः। तत्र लिङ्ग अनन्वयिनी या भावना सा अपेक्षते इति। तस्यां भावनायां प्रकारी भवतां पदार्थानाम् अनुगमः अत्र कृतः अस्ति आदौ। निपातोपसर्गप्रातिपदिकातिरिक्तः यः शब्दः तद्गम्यः अर्थः इत्यनेन अत्र शब्दस्य केषां शब्दानाम् अर्थाः अत्र न भासन्ते तान् सर्वान् शब्दान् अत्र तेषां सर्वेषामपि शब्दानां व्यावृत्तिः कृता अस्ति। निपातार्थः कदाचित् अन्यत्राप्यन्वयितुं प्रभवति, यथा निपातः इत्यनेन अत्र चकारः यदि स्वीक्रियते चकारस्य समुच्चयः अर्थः यदग्नये च प्रजापतये च सायं जुहोति इत्येवमस्ति। अत्र चकारार्थः समुच्चयः प्रजापतिरूपप्रातिपदिकस्य यः अर्थः तस्मिन् अर्थे अन्वेति इति स्वीक्रियते। समुच्चयविशिष्टप्रजापतिः इत्येवमर्थः भवति इति मीमांसकानां सिद्धान्तः, पूज्यपादानां सिद्धान्तः। तत्र निपातार्थस्य कृतौ अप्यन्वयः इष्यते, अन्यत्राप्यन्वयः इष्यते। अतः तस्य सङ्ग्रहः अत्र न कर्तव्यः, यतोहि अन्यत्राप्यन्वयः इष्यते किल। तत्र सामान्यतः नयर्थः अस्ति चेत् इदानीमेव अत्र पूर्वं नयर्थस्य कृतौ अन्वयः इत्येवम् उक्तं। नै अपि कश्चित् निपातः अस्ति, तदर्थस्य कृतौ अन्वयः सम्भाव्यते, परन्तु अन्यत्र तावत् चकारादीनां ये अर्थाः ते अन्यत्रापि अनुयन्ति इति कृत्वा कृतौ तेषां नियततया प्रकारत्वमिति नास्ति। अतः अन्यत्रापि तेषाम् अन्वयः व्युत्पन्नः, यथा तात्पर्यमस्ति तथा अन्वयः भवति। अतः तेषां तत्र व्यावृत्तिः कर्तव्या। अतः निपात अतिरिक्तः यः शब्दः इत्येवम्। उपसर्गातिरिक्तः यः शब्दः, अत्र उपसर्गाणां द्योतकत्वमेव यद्यपि तत्र, परन्तु अत्र उपसर्ग अत्र उपतिष्ठते इत्यादि उपसर्गस्थले पृष्ठैरुपतिष्ठते इत्यादि विधिस्थले यः उपसर्गः तस्य अर्थः धात्वर्थे अन्वेति इत्येवं। तस्मात् कृतौ एव अन्वेति इति निर्बन्धः नास्ति, कृतौ प्रकारी भवति इति निर्बन्धः नास्ति। तस्मात् उपसर्ग इति पदमपि व्यावर्तनीयं, तदर्थः अन्यत्राप्यन्वेति इति। तस्मात् उपसर्ग अतिरिक्तः इत्येवम् उक्तम्। यदि उपसर्गाणां द्योतकत्वमिति पक्षः, इदानीं मया वाचकत्वमिति पक्षम् अनुसृत्य उक्तं, द्योतकत्वमिति यदि पक्षः तर्हि उपसर्गव्यावृत्तिः किमर्थमपेक्षते? सः अर्थं द्योतयत्येव किल इति चेदपि तत्र उपसर्गपदेन तत्र सामान्यतः उपपदविभक्तिस्थले तत्र अन्यदपि एवं किञ्चित् प्रयुज्यते, यथा वृक्षं प्रति सिञ्चति इत्येवं रीत्या तत्रापि तेषां तत्र उपसर्गः इति व्यवहारो नास्ति, उपसर्गः क्रियायोगे इत्येव तत्र
उच्यते क्रियायोगे सत्ये उपसर्गः इति संज्ञा गतिसंज्ञा भवति चेदपि अन्यत्र तावत् उपसर्गः इति संज्ञा दृष्टा अस्ति इति कृत्वा तदेव अत्र आप्तरूपेण उच्यते तादृश उपपदविभक्तिस्थले प्रयुज्यमानानाम् उपसर्गाणां नाम उपपदविभक्तिप्रयोजकीभूतानाम् उपसर्गाणां कृतौ एव अन्वयः इति नास्ति निर्बन्धः तदन्यत्राप्यन्वयति तेषां तु तत्र अर्थ वाचकत्वं स्वीक्रियते उपपदविभक्तिस्थले तादृशस्थले धातुसमभिव्याहृतस्य तु धातोः अनेकार्थकत्वम् अस्ति इति कृत्वा सः अंशः द्योत्यते इति उच्यते चेदपि अन्यत्र उपपदविभक्तिप्रयोजकीभूतस्य उपसर्गस्य वाचकत्वं स्वीक्रियते तस्मिन् स्थले तु सः अर्थः उपसर्गार्थः अन्यत्रापि अन्वेति इति वक्तव्यं तथा सति उपसर्गार्थस्य नियमेन कृतो प्रकारत इति निर्बन्धः नास्ति अतः उपसर्गरूपपदं व्यावृत्तमस्ति अतः निपातोपसर्ग अतिरिक्तः यः शब्दः किञ्च प्रातिपदिकस्यापि शब्दस्य व्यावृत्तिः कर्तव्या किमर्थं प्रातिपदिकार्थः नियमेन विभक्त्यर्थे अन्वयति प्रातिपदिकार्थस्य सर्वत्र विभक्त्यर्थे अन्वयः नैयायिकानां सुन्दरः रामः इत्यत्र सुन्दररूपप्रातिपदिकार्थः प्रातिपदिकार्थान्तरे अन्वयति रामे अभेदसम्बन्धेन अस्माकं तथा नास्ति नियमेन विभक्त्यर्थे एव प्रातिपदिकार्थस्य अन्वयः अतः कृतौ प्रातिपदिकार्थस्य प्रकारत्वं नास्ति अस्माभिः इदानीं किं क्रियमाणमस्ति इति चेत् कृतौ प्रकारीभवतां पदार्थानाम् अनुगमः क्रियते निपातार्थस्य उपसर्गार्थस्य प्रातिपदिकार्थस्य च कृतौ प्रकारत्वं नास्ति निपातोपसर्गयोः कदाचित् स्यात् उपसर्गार्थयोः कदाचित् स्यात् प्रातिपदिकार्थस्य कदाचिदपि कृतौ प्रकारत्वं न भवति तस्मात् तानि पदानि व्यावृत्तानि तदतिरिक्तः यः शब्दः निपात उपसर्गं प्रातिपदिकं च त्यक्त्वा अन्ये ये शब्दाः तद्गम्यः यः अर्थः इत्येवं तर्हि इदानीम् एतेषाम् अर्थानां तत्र अनुगमे अन्तर्भावो नास्ति कृतेः उपरि प्रकारीभवतेषु पदार्थेषु प्रकारीभवत्सु पदार्थेषु एतेषाम् अर्थानां तत्र ग्रहणं न कर्तव्यं किमर्थं पदान्येव तत्र व्यावृत्तानि तदतिरिक्तः यः शब्दः तद्गम्यः अर्थः एव अत्र ग्राह्यः इति पदस्य व्यावृत्तिः कृता तदतिरिक्तशब्दो नाम कः शब्दः भवति इति चेत् विभक्तिरस्ति अनन्तरं धातुः वर्तते विभक्तिः इत्यनेन पदेन तत्र सुब्विभक्तिः मम विवक्षिता अस्ति सुब्विभक्तिरस्ति धातुरस्ति आख्यातेन आख्यातमस्ति इत्येवं यानि पदानि वर्तन्ते तेषां सर्वेषाम् अत्र ग्रहणं सम्भाव्यते इति तदतिरिक्तः यः शब्दः विभक्तिः धातुः आख्यातम् इत्येवं रूपेण यः शब्दः तादृशशब्दगम्यः यः अर्थः इति अयमिदानीं तदतिरिक्तशब्दगम्यः अर्थः कृतौ प्रकारीभूताः भवन्ति तदतिरिक्तशब्दगम्यः यो यः अर्थः सः तत्र प्रकारीभूतो भवति वा इति चेन्न भवति यतोहि तदतिरिक्तशब्दः इत्यनेन विभक्तिः सुब्विभक्तिः स्वीकर्तुं शक्यते सुब्विभक्तेः त्रिषु शक्तिर्भवति को इति चेत् लिङ्गे संख्यायां कारके च लिङ्गसंख्यकारकासु विभक्तेः शक्यत्वम् अस्ति तर्हि तत्र लिङ्गसंख्ययोः कारके एव अन्वयः इष्यते अतः लिङ्गसंख्ययोः कृतेः उपरि प्रकारविधया भानमेव नास्ति तर्हि इमौ अर्थौ अपि व्यावर्तनीयौ अत्र शब्दव्यावृत्तिः कर्तुं न शक्यते यतोहि तादृशविभक्तिगम्यः यः कारकरूपपदार्थः तस्य कृतेः उपरि प्रकारविधया भानमस्ति अतः अत्र शब्दस्य व्यावृत्तिः कर्तुं न शक्यते यथा निपातोपसर्गप्रातिपदिकमित्येवं शब्दस्य व्यावृत्तिः कृता तद्वत् अत्र विभक्तिरूपशब्दस्य व्यावृत्तिः कर्तुं न शक्यते विभक्त्यतिरिक्तशब्दगम्यः इत्युच्यते चेत् कृतेः उपरि प्रकारीभवतां कारकाणां सङ्ग्रहः न कृतः स्यात् अतः अत्र शब्दव्यावृत्तौ विभक्तेः प्रवेशः न कृतः अपि तु तादृश अतिरिक्तशब्दगम्यः यो यः अर्थः इत्युक्त्वा अर्थस्य व्यावृत्तिः क्रियते अर्थस्य सङ्कोचः क्रियते तदेव उक्तं सुबुपात्तलिङ्गसङ्ख्या व्यतिरिक्तः अर्थः सुब्रूपविभक्तिः तदुपात्त तद्बोधिते ये लिङ्गसङ्ख्ये
बोधितं यद् लिङ्गं या च संख्या तादृश अर्थद्वयं त्यक्त्वा यः अन्यः अर्थः इत्येवं लिङ्गसंख्या सुबुपात्तलिङ्गसंख्या त्यक्त्वा अन्यः अर्थः तत्र लिङ्गसंख्या इत्येव भवतु सुबुपात्तमिति किमर्थमिति चेत् तत्र आख्यातोपात्तायाः संख्यायाः भावनायाम् अन्वयः इष्यते पचति इत्यत्रापि एकत्वं बुध्यते आख्यातेन तस्याः संख्यायाः भावनायाम् अन्वयः इष्यते तस्मात् सुबुपात्तलिङ्गसंख्या इत्येवं विशेषणं दत्तम् इत्येतदर्थद्वयं त्यक्त्वा यो यः अर्थः इत्येवम् आहत्य शब्दस्य व्यावृत्तिः कृता अस्ति निपातोपसर्गप्रातिपदिकरूपशब्दानां व्यावृत्तिः कृता तान् शब्दान् त्यक्त्वा अन्ये ये शब्दाः के अवशिष्टाः वर्तन्ते इति चेत् विभक्तिः धातुः आख्यातमिति शब्दाः अवशिष्टाः तादृशशब्दगम्यः यः अर्थः इत्यनेन लिङ्गं संख्याकारकम् इति विभक्त्या बुध्यते धातुना धात्वर्थः बुध्यते आख्यातेन कृतिः नाम कृतेरपि बोधः अस्ति कालस्य बोधः भवति संख्यायाः बोधः भवति अनन्तरं तत्र विधिप्रत्ययः अस्ति चेत् विधेर्बोधः भवति इत्येवं येषाम् अर्थानां तत्र बोधः भवति ते सर्वेप्यर्थाः अत्र बुध्यन्ते तेषु लिङ्गसंख्ययोः कृतौ प्रकारत्वं नेष्यते इति कृत्वा लिङ्गसंख्या नाम सुबुपात्तसंख्या तयोः कारकेव अन्वयः अस्ति इति कृत्वा सुबुपात्तलिङ्गसंख्या व्यतिरिक्तः अर्थः तर्हि के अवशिष्टाः कारकम् अनन्तरं धात्वर्थः आख्यातोपात्ता संख्या आख्यातोपात्तः कालः विधिः इत्येवं पदार्थाः अवशिष्टाः इति अतः सुबुपात्तलिङ्गसंख्या व्यतिरिक्तः अर्थः तत्प्रकारक शाब्दबुद्धित्वावच्छिन्नं प्रति इत्येवं तत्प्रकारक तादृश अर्थनिष्ठप्रकारता निरूपित विशेष्यता सम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति तर्हि अत्र विधिरूपः यः अर्थः इति ते सर्वेपि ये अर्थाः परिगणिताः तादृश अर्थनिष्ठप्रकारतानिरूपितविशेष्यता कृतौ अस्ति तादृशविशेषतासम्बन्धेन शाब्दबोधः कृतौ वर्तते तस्यामेव कृतौ लिङ्ग अनन्वयि भावना विशेष्यतासम्बन्धेन आख्यातपदजन्योपस्थितिरपि वर्तते आख्यातपदजन्य उपस्थितिः भावना उपस्थितिः सा च भावना कीदृशी इति चेत् लिङ्ग अनन्वयिनी भावना अस्ति तादृशभावना विशेषतासम्बन्धेन तादृशविशेषतासम्बन्धेन पदार्थोपस्थितिः आख्यातजन्योपस्थितिः भावनायां वर्तते इति कृत्वा कार्यकारणभावः उक्तः भवति इत्येवम् एवं कारणमित्येकः एव सः इत्येवम् अत्र विधेः भावनायाम् अन्वयः उक्तः भवति तत्र नयि सत्त्वं वा भवतु नयि असत्त्वं वा भवतु विधेः भावनायाम् अन्वयः उक्तः भवति प्रथमान्ताद्यर्थोऽपि तत्र सङ्गृहीतो भवति वस्तुतः प्रथमान्तार्थस्य प्रातिपदिकस्य यः अर्थः सः विभक्त्यर्थे एव अन्वेति विभक्त्यर्थः एव अत्र अन्वेति इति कृत्वा प्रातिपदिकार्थस्य प्रथमान्तस्य नाम प्रथमान्तं नाम किं प्रातिपदिकं भवति प्रथमा अन्ते यस्य प्रथमा अन्ते यस्य वर्तते अन्तः यस्य वर्तते तत् प्रथमान्तम् इत्यनेन प्रातिपदिकं स्वीक्रियते प्रातिपदिकस्य यः अर्थः सः विभक्त्यर्थे प्रथमायाः यः अर्थः तत्रैव अन्वेति तस्य सामान्यतः आधेयता संसर्गेण आख्यातार्थपृकविति अग्रे गत्वा नोच्यते तत्र सर्वत्र प्रातिपदिकार्थस्य विभक्त्यर्थे एव अन्वयः इति अग्रे उत्तरभागे प्रथमनिरूपणकाले उच्यते एव
यतोहि एवमपि कार्यकारणभावः अस्ति। प्रातिपदिकार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति विभक्त्युपात्तलिङ्गसङ्ख्या व्यतिरिक्त अर्थविषयक उपस्थितिः कारणम् इत्येवं कार्यकारणभावः वर्तते। अतः प्रथमान्तार्थस्यापि तत्र अन्वयः वक्तव्यः एव। परन्तु तर्हि एतैः प्रथमान्तार्थस्य आधेयत्वसंसर्गेण आख्यातार्थकृतौ इति कथमुच्यते इति प्रश्नः स्यात्। इदं पाणिनिमतानुरोधेन उच्यते। प्रातिपदिकार्थलिङ्गसङ्ख्यापरिमाणवचनमात्रे प्रथमा इत्येवं प्रथमाविभक्तेः कः अर्थः? प्रातिपदिकस्य यः अर्थः स एव अर्थः। तर्हि प्रातिपदिकार्थः एव विभक्त्यर्थः जातः प्रथमास्थले। प्रातिपदिकार्थलिङ्गसङ्ख्या परिमाणवचनमात्रे प्रथम इत्यनेन सूत्रेण आचार्यैः एवम् उपदिष्टं। प्रथमायाः प्रातिपदिकस्य यः अर्थः सोऽप्यर्थः अस्ति। तर्हि प्रातिपदिकस्य अर्थः कः? चैत्रादिरूप अर्थः कर्ता यः भवति तादृशः अर्थः। सः इदानीं विभक्त्यर्थः सञ्जातः। अतः प्रथमान्तार्थस्य विभक्त्यर्थत्वमप्यस्ति इति कृत्वा विभक्त्यर्थः अत्र उक्तः एव अस्ति। सुपुपात्तलिङ्गसङ्ख्या व्यतिरिक्तः अर्थः प्रथमान्तार्थोऽपि भवति। अतः यतोहि प्रथमायाः प्रातिपदिकस्य अर्थः सैव अर्थः, स च लिङ्गसङ्ख्या व्यतिरिक्तः अस्ति। तस्य कृतौ प्रकारविधजा भानम् अङ्गीकर्तुं शक्यते। एवम् अतः प्रातिपदिकार्थस्यापि अत्र अस्य प्रातिपदिकार्थस्य विभक्त्यर्थत्वमप्यस्ति इति कृत्वा आख्यातार्थकृतौ अन्वयः पाणिनिमतानुरोधेन वक्तुं शक्यते। विध्यर्थस्य अपि अनेन कार्यकारणभावेन सङ्ग्रहः भवति। तत्र नैसमभिव्याहारः भवतु मा वा भवतु, विध्यर्थस्यापि अनेन कार्यकारणभावेन सङ्ग्रहः अस्ति। तत्र पूर्वं सम्बन्धभेदेन कार्यकारणभावः भेदेन उक्तः। तत्र किञ्चित् निर्बन्धः इदं नास्ति। सम्बन्धमनादाय एव चिन्त्यते, प्रकारविशेष्यभावमादाय। तत्र प्रकारीभवतां पदार्थानाम् अनुगमः अस्ति चेत् अलं, सम्बन्धस्य अनुगमः नास्ति चेदपि श्रमः नास्ति इत्येवम् अभिप्रेत्य अत्र एवं निरूपणम्। अतः विध्यर्थोऽपि तत्रैव अन्वेति। विध्यर्थस्य प्रथमान्तार्थस्य च विध्यर्थस्य नैसत्वे नय असत्वे प्रथमान्तार्थस्य च सर्वत्र उक्तरीत्या कृतो अन्वयः अस्ति। अत्र इदानीं श्रमः एकः कः इति चेत् नयर्थस्य अन्वयः उपपादयितुं न शक्यते इति। किमर्थं? निपात अतिरिक्तः यः शब्दः तद्गम्यः अर्थः इत्यनेन निपातार्थः अत्र स्वीकर्तुं न शक्यते। यतोहि निपातशब्दं त्यक्त्वा अन्यः यः शब्दः तस्य यः अर्थः इत्यनेन इदानीं निपातार्थः स्वीकर्तुं न शक्यते। यतोहि निपातं त्यक्त्वा अन्यः शब्दः तस्य अर्थः इत्यनेन नयर्थः स्वीकर्तुं न शक्यते। तर्हि अत्र नयर्थस्य सङ्ग्रहः न भवति किल इति चेत् इष्यते। अत्र निपातानाम् अन्यत्राप्यन्वयः पूर्वोक्तरीत्या चार्थस्य चकारस्य यः अर्थः समुच्चयः सः प्रजापतौ अपि प्रकारीभूय भासते इत्युक्तं। यदग्नेय च प्रजापतये च इत्येवम्। कृतौ अपि अन्वयः इष्यते। यथा इदानीं नयर्थस्य कृतौ अन्वयः अस्माभिरुच्यते एव। अन्यत्रापि तथा वर्तते चेत् अन्यत्रापि अन्वयः एवं स्वीक्रियते। निपातानां यत्र क्वचिदपि अन्वयः प्रसिद्धः। अतः एतदर्थम् ईषत् अन्यः कश्चन कार्यकारणभावः अनुसन्धातव्यो भवति। यतोहि अत्र निपात अतिरिक्तः शब्दः इत्युक्तत्वात् अभावस्य तत्र ग्रहणं कर्तुं न शक्यते। यतोहि तादृश अभावः एतत् निपातगम्यो भवति। यतोहि निपातरूपशब्दव्यावृत्तिस्थले निपातस्य व्यावृत्तिः कृता चेत् तद्भिन्नः यः शब्दः तद्गम्यः अर्थः कदाचिदपि अभावः न भवति नाम इति। अतः अत्र ईषते निरूपणे अन्यथा निरूपणीयं भवति। तत्र अन्यथा कश्चन कार्यकारणभावः अत्र अन्वेषणीयो भवति इति वस्तुतः। परन्तु
अत्र एवं तात्पर्यं वक्तुं शक्यते ग्रन्थकर्तुः एकः एव कार्यकारणभावः इति उक्तं यद्यपि इदानीं मदुक्तरीत्या नयर्थस्य अत्र प्रकारविधयसङ्ग्रहः न कृतः यतोहि निपातभिन्नः शब्दः इति उक्तत्वात् इत्येवं मया उक्तं तथापि सप्तमीप्रकरणे एवमेकमुच्यते तत्र नयः तात्पर्यग्राहकत्वं स्वीकृत्य आख्यातस्यैव कृत्यभावे लक्षणा इति तथा तत्र उच्यते कश्चित् पक्षः अस्ति तस्मिन् पक्षे तु श्रमः नास्ति आख्यातार्थः एव इदानीम् अभावो भवति अतः तत्र तादृशस्थलम् अभिप्रेत्य सर्वत्र इदानीं नैसमभिव्याहारे एवमपि वक्तुं शक्यते इति कश्चित् पक्षः अस्ति तस्मिन् पक्षे तु एकः एव कार्यकारणभावः इति वक्तुं शक्यते नयर्थस्य तत्र सङ्ग्रहः अपेक्षते इति प्रकारविधजाभानम् अपेक्षते इत्यादि निर्बन्धो नास्ति तत्र कृत्यभावः एव विशेष्यः भवति इत्येवं रीत्या अतः तस्मिन् पक्षे इदं सर्वं घटते अन्यथा तत्र अपरः कार्यकारणभावः अनुसन्धेयः एव यथा अत्र लिङ्गसङ्ख्ययोः कारके अन्वयः अस्ति सः अनेन कार्यकारणभावेन न सङ्गृहीतः अस्ति अनन्तरं प्रातिपदिकार्थस्य विभक्त्यर्थे अन्वयः अस्ति सोऽपि अनेन कार्यकारणभावेन न सङ्गृहीतः अस्ति अनन्तरं निपातोपसर्गाणां स्थलविशेषे प्रातिपदिकार्थे अन्वयः स्थलविशेषे कृतौ अन्वयः स्थलविशेषे धात्वर्थे अन्वयः इत्येवम् अननुगमः अस्ति सोऽपि तत्र अर्थः तादृश तत्र प्रकारविशेषभावः भिद्यते अतः अन्यः एव तत्र कार्यकारणभावः कल्पनीयः यद्यपि अतः अत्र पूर्वोक्तया रीत्या येषु अंशेषु तत्र नैयायिकानां मते दूषणं कृतं तान् अंशानादाय अत्र एकः कार्यकारणभावः इति इत्येवं चिन्त्यं प्रथमान्तार्थस्थलेपि श्रमः नास्ति पाणिनिमतानुरोधेन प्रथमाविभक्तेः प्रथमान्तार्थः अर्थः तस्मात् तस्य तत्र भावनायाम् अन्वयः अस्ति इत्येव नयर्थस्थले सप्तमी प्रकरणे उच्यमानः यः अंशः नयः तात्पर्यग्राहकत्वं स्वीकृत्य कृत्यभावः लक्ष्यते इति यः अंशः अस्ति तादृश अंशमादाय अपि तत्र श्रमः नास्ति इत्यपि वक्तुं शक्यते तथा सति अत्र पङ्क्तिविरोधस्य नयर्थस्य सर्वत्र प्रतियोगितासंसर्गेण कृतौ इति यदुक्तम् ईषद्विरुध्यते परन्तु एकः एव कार्यकारणभावः इति पक्षान्तरे अनुधावनं कृतमस्ति अतः अयमंशः प्रथमपक्षानुरोधेन अयमंशः उक्तः वक्ष्यमाणरीत्या एकः एव इति पक्षे तु नयः तात्पर्यग्राहकत्वं स्वीकृत्य अत्र आख्यातस्यैव कृत्यभावे लक्षणा भावनाभावे लक्षण इत्यपि वक्तुं शक्यते श्रमः नास्ति तत्काले अयं सम्बन्धः भिद्यते सुप्रयोज्य अभावप्रतियोगित्वम् इति न भवति सुप्रयुक्तत्वम् इत्याद्येव वक्तुं शक्यते तत्र ईषत् अन्यथा भवति तं पक्षमाश्रित्य अत्र एकः एव इति नयर्थमपि स्वीकृत्य एकः एव इत्यपि वक्तुं शक्यते यतोहि सः अर्थः अत्रैव प्रविष्टो भवति इति आख्यातेनैव बोद्धो भवति इत्येवं रीत्या तत्र मीमांसकमते लाघवप्रदर्शनं कृतमस्ति इति अग्रे दूषणान्तरमुच्यते मीमांसकमते तदग्रिमकक्षायां पश्यामः नमस्कारः